श्रीलक्ष्म्यष्टोत्तरशतनामस्तोत्रं ॐ देव्युवाचां देवदेवमहादेव त्रिकालग्नमहेश्वरा कर भक्तानुग्रहकारका अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वता ईश्वर उवाचां देवी महाभागे महाभाग्यप्रदायकम् सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदं राजवस्यकरं दिव्यं गुह्याद्गुह्यतमं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां वरान्तानां निदीनां नित्यदायकम् समस्तदेवसंसेव्या मणिमाजष्टसिद्धिदं किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकं तव प्रीत्या जवक्ष्यामि समाहितमनाशृणु अष्टोत्तरशतस्या महालक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तम् त्यक्तिस्तु भुवनेश्वरी अङ्गन्यासः करन्यास स्प इत्यादिप्रकीर्तिता ज्ञानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टवरप्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कज शङ्खपद्मनिधिभिर्युक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतरां सुखगन्धमार्यशोभे भगवति हरिवल्लभे मनोग्ने त्रिभुवनभूतकरिप्रसीद मह्यं प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदाम् श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वदां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिञ्चदितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षीं क्रोधसम्भवाम् अनुग्रहप्रदां बुद्धिमनगां हरिवल्लभां अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्दिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं पुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं दनधान्यकरीं सिद्धिं त्रैनसौम्यशुभप्रदां नृपवे स्म गतानन्दां वरलक्ष्मीं वसुप्रदां सुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवत् ब्रह्मेन्द्रगङ्गाधराम् त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनी विश्वमाता क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मीः प्रसीदसततं नमतां शरण्ये त्रिकालं यो जपे द्विद्वान् षण्मासं विजितेन्द्रिया दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोच्य यत्नता देवी पुण्यमष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्मदरिद्रता भृगुवारे शतं धीमान् पटे द्वःसरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रता भुक्त्वा तु विपुलान् भोगानस्या सायुज्यमाप्नुयात् प्रातःकाले पटेन्नित्यं सर्वदुःखोपशान्तये पटं स्तु चिन्तये देवीं सर्वाभरणभूषितां श्रीलक्ष्म्यष्टोत्तरशतनामस्तोत्रं समाप्तम्